ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते य एवं वेद योपामायतनौ वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनौ वेद आयतनवान् भवते आपो वा अग्निरायतनम् आयतनवान् भवते य एवं वेद योपामायतनौ वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनौ वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते य एवं वेद योपामायतनौ वेद आयतनवान् भवते असौ वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतपत आयतनौ वेद आयतनवान् भवते आपो वा अमुष्यतपत आयतनम् आयतनवान् भवते य एवं वेद योपामायतनौ वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनौ वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते य एवं वेद योपामायतनौ वेद आयतनवान् भवते